शब्द रूपाणि संज्ञा पदानि। कारक, कारक चिन्ह, विभक्ति। कर्ता ने, प्रथमा कर्म को, द्वितीया करण से, द्वारा, तृतीया संप्रदान को, के लिए, चतुर्थी अपादान से अलग होने के अर्थ में, पंचमी संबंध का, के, की, षष्ठी अधिकरण में, पर, सप्तमी संबोधन हे, हो, अरे, संबोधन। बालक अकारांत पुल्लिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा बालकः, बालक ने, बालकौ दो बालकों ने, बालकाः दो से अधिक बालकों ने। द्वितीया बालकम, बालक को, बालकौ दो बालकों को, बालकान दो से अधिक बालकों को। तृतीया बालकेन, बालक द्वारा, बालकाभ्याम दो बालकों से, बालकैः सभी बालकों से, कई बालकों के द्वारा। चतुर्थी बालकाय, बालक के लिए, बालकाभ्याम दो बालकों के लिए, बालकेभ्यः कई बालकों के लिए। पंचमी बालकात्, बालक से, बालकाभ्याम दो बालकों से, बालकेभ्यः कई बालकों से। षष्ठी बालकस्य, बालक का, बालकयोः दो बालकों का, बालकानां कई बालकों का। सप्तमी बालके, बालक में अथवा पर, बालकयोः दो बालकों में अथवा पर, बालकेषु कई बालकों में अथवा पर। संबोधनम हे बालक, हे बालक, हे बालकौ, हे दो बालकों, हे बालकाः, हे अनेक बालकों। राम अकारांत पुल्लिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा रामः, रामौ, रामाः। द्वितीया रामं, रामौ, रामान्। तृतीया रामेण, रामाभ्यां, रामैः। चतुर्थी रामाय, रामाभ्यां, रामेभ्यः। पंचमी रामात्, रामाभ्यां, रामेभ्यः। षष्ठी रामस्य, रामयोः, रामाणां। सप्तमी रामे, रामयोः, रामेषु। संबोधन हे राम, हे रामौ, हे रामाः। अकारांत पुल्लिंग शब्द नर, गज, देव, जनक, छात्र, मृग, छात्र आदि के रूप इसी प्रकार चलेंगे। लता आकारांत स्त्रीलिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा लता, लते, लताः। द्वितीया लताम, लते, लताः। तृतीया लतया, लताभ्यां, लताभिः। चतुर्थी लतायै, लताभ्यां, लताभ्यः। पंचमी लतायाः, लताभ्यां, लताभ्यः। षष्ठी लतायाः, लतयोः, लतानां। सप्तमी लतायां, लतयोः, लतासु। संबोधनम हे लते, हे लते, हे लताः। गंगा आकारांत स्त्रीलिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा गंगा, गंगे, गंगाः। द्वितीया गंगाम, गंगे, गंगाः। तृतीया गंगया, गंगाभ्यां, गंगाभिः। चतुर्थी गंगायै, गंगाभ्यां, गंगाभ्यः। पंचमी गंगायाः, गंगाभ्यां, गंगाभ्यः। षष्ठी गंगायाः, गंगयोः, गंगानां। सप्तमी गंगायां, गंगयोः, गंगासु। संबोधनम हे गंगे, हे गंगे, हे गंगाः। आकारांत स्त्रीलिंग शब्द गीता, कन्या, सभा, सेना, दया, माया, सीता आदि के रूप इसी प्रकार चलेंगे। पति इकारांत पुल्लिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा पतिः, पति, पतयः। द्वितीया पतिम, पति, पतीन्। तृतीया पत्या, पतिभ्यां, पतिभिः। चतुर्थी पत्ये, पतिभ्यां, पतिभ्यः। पंचमी
पत्युः पतिभ्यां पतिभ्यः। षष्ठी पत्युः पत्योः पतीनां। सप्तमी पत्यौ पत्योः पतिषु। संबोधनम् हे पते, हे पति, हे पतयः। मुनि इकारांत पुल्लिंग। विभक्ति एकवचनम द्विवचनम बहुवचनम। प्रथमा मुनिः मुनि मुनयः। द्वितीया मुनिम मुनि मुनीन्। तृतीया मुनिना मुनिभ्यां मुनिभिः। चतुर्थी मुनयः मुनिभ्यां मुनिभ्यः। पंचमी मुनेः मुनिभ्यां मुनिभ्यः। षष्ठी मुनेः मुनयोः मुनीनां। सप्तमी मुनौ मुन्योः मुनिषु। संबोधनम् हे मुने, हे मुनि, हे मुनयः। इकारांत पुल्लिंग शब्द रवि, कवि, कपि, हरि, अतिथि, ऋषि आदि के रूप इसी प्रकार चलेंगे। मति बुद्धि इकारांत स्त्रीलिंग। विभक्ति एकवचनम द्विवचनम बहुवचनम। प्रथमा मतिः मति मतयः। द्वितीया मतिम मति मतीः। तृतीया मत्या मतिभ्यां मतिभिः। चतुर्थी मत्यै मतिभ्यां मतिभ्यः। पंचमी मत्याः मतिभ्यां मतिभ्यः। षष्ठी मत्याः मत्योः मतीनां। सप्तमी मत्यां मत्योः मतिषु। संबोधनम् हे मते, हे मति, हे मतयः। नदी ईकारांत स्त्रीलिंग। विभक्ति एकवचनम द्विवचनम बहुवचनम। प्रथमा नदी नद्यौ नद्यः। द्वितीया नदीं नद्यौ नदीः। तृतीया नद्या नदीभ्यां नदीभिः। चतुर्थी नद्यै नदीभ्यां नदीभ्यः। पंचमी नद्याः नदीभ्यां नदीभ्यः। षष्ठी नद्याः नद्योः नदीनां। सप्तमी नद्यां नद्योः नदीषु। संबोधनम् हे नदी, हे नद्यौ, हे नद्यः। साधु सज्जन उकारांत पुल्लिंग। प्रथमा साधुः साधु साधवः। द्वितीया साधुं साधु साधून्। तृतीया साधुना साधुभ्यां साधुभिः। चतुर्थी साधवे साधुभ्यां साधुभ्यः। पंचमी साधोः साधुभ्यां साधुभ्यः। षष्ठी साधोः साधवोः साधूनां। सप्तमी साधौ साधवोः साधुषु। संबोधनम् हे साधो, हे साधु, हे साधवः। पितृ पिता ऋकारांत पुल्लिंग। प्रथमा पिता पितरौ पितरः। द्वितीया पितरं पितरौ पितृन्। तृतीया पित्रा पितृभ्यां पितृभिः। चतुर्थी पित्रे पितृभ्यां पितृभ्यः। पंचमी पितुः पितृभ्यां पितृभ्यः। षष्ठी पितुः पित्रोः पितॄणां। सप्तमी पितरि पितरोः पितृषु। संबोधनम् हे पितः, हे पितरौ, हे पितरः। मात्रे माता ऋकारांत स्त्रीलिंग। प्रथमा माता मातरौ मातरः। द्वितीया मातरं मातरौ मातृभिः। तृतीया मात्रा मातृभ्यां मातृभिः। चतुर्थी मातरे मातृभ्यां मातृभ्यः। पंचमी मातुः मातृभ्यां मातृभ्यः। षष्ठी मातुः मात्रोः मातॄणां। सप्तमी मातरि मात्रोः मातृषु। संबोधनम् हे मातः, हे मातरौ, हे मातरः। फलं फल अकारांत नपुंसकलिंग। प्रथमा फलं फले फलानि। द्वितीया फलं फले फलानि। तृतीया फलेन फलाभ्यां फलैः। चतुर्थी फलाय फलाभ्यां फलेभ्यः। पंचमी फलात् फलाभ्यां फलेभ्यः। षष्ठी फलस्य फलयोः फलानां। सप्तमी फले फलयोः
फलेषु। संबोधनम हे फल, हे फले, हे फलानि। मधु शहद, उकारांत नपुंसकलिंग। प्रथमा मधु, मधूनि, मधूनि। द्वितीया मधु, मधुनि, मधूनि। तृतीया मधुना, मधुभ्यां, मधुभिः। चतुर्थी मधुने, मधुभ्यां, मधुभ्यः। पंचमी मधुनः, मधुभ्यां, मधुभ्यः। षष्ठी मधुनः, मधुनोः, मधूनां। सप्तमी मधुनि, मधुनोः, मधुषु। संबोधनम हे मधो, हे मधुनि, हे मधूनि। शब्द रूपाणि सर्वनाम पदानि। तत् वह पुल्लिंग। विभक्ति एकवचनम, द्विवचनम, बहुवचनम। प्रथमा सह, तौ, ते। द्वितीया तम, तौ, तान्। तृतीया तेन, ताभ्यां, तैः। चतुर्थी तस्मै, ताभ्यां, तेभ्यः। पंचमी तस्मात्, ताभ्यां, तेभ्यः। षष्ठी तस्य, तयोः, तेषां। सप्तमी तस्मिन्, तयोः, तेषु। तत् वह स्त्रीलिंग। प्रथमा सा, ते, ताः। द्वितीया तां, ते, ताः। तृतीया तया, ताभ्यां, ताभिः। चतुर्थी तस्यै, ताभ्यां, ताभ्यः। पंचमी तस्याः, ताभ्यां, ताभ्यः। षष्ठी तस्याः, तयोः, तासां। सप्तमी तस्यां, तयोः, तासु। तत् वह नपुंसकलिंग। प्रथमा तत्, ते, तानि। द्वितीया तत्, ते, तानि। तृतीया तेन, ताभ्यां, तैः। चतुर्थी तस्मै, ताभ्यां, तेभ्यः। पंचमी तस्मात्, ताभ्यां, तेभ्यः। षष्ठी तस्य, तयोः, तेषां। सप्तमी तस्मिन्, तयोः, तेषु। यत् जो पुल्लिंग। प्रथमा यः, यौ, ये। द्वितीया यं, यौ, यान्। तृतीया येन, याभ्यां, यैः। चतुर्थी यस्मै, याभ्यां, येभ्यः। पंचमी यस्मात्, याभ्यां, येभ्यः। षष्ठी यस्य, ययोः, येषां। सप्तमी यस्मिन्, ययोः, येषु। यत् जो स्त्रीलिंग। प्रथमा या, ये, याः। द्वितीया यां, ये, याः। तृतीया यया, याभ्यां, याभिः। चतुर्थी यस्यै, याभ्यां, याभ्यः। पंचमी यस्याः, याभ्यां, याभ्यः। षष्ठी यस्याः, ययोः, यासां। सप्तमी यस्यां, ययोः, यासु। यत् जो नपुंसकलिंग। प्रथमा यत्, ये, यानि। द्वितीया यत्, ये, यानि। तृतीया येन, याभ्यां, यैः। चतुर्थी यस्मै, याभ्यां, येभ्यः। पंचमी यस्मात्, याभ्यां, येभ्यः। षष्ठी यस्य, ययोः, येषां। सप्तमी यस्मिन्, ययोः, येषु। एतत् यः पुल्लिंग। प्रथमा एषः, एतौ, एते। द्वितीया एतम्, एतौ, एतान्। तृतीया एतेन, एताभ्यां, एतैः। चतुर्थी एतस्मै, एताभ्यां, एतेभ्यः। पंचमी एतस्मात्, एताभ्यां, एतेभ्यः। षष्ठी एतस्य, एतयोः, एतेषां। सप्तमी एतस्मिन्, एतयोः, एतेषु। एतत् यः स्त्रीलिंग। प्रथमा एषा, एते, एताः। द्वितीया एताम्, एते, एताः। तृतीया एतया, एताभ्यां, एताभिः। चतुर्थी एतस्यै, एताभ्यां, एताभ्यः। पंचमी एतस्या, एताभ्यां, एताभ्यः। षष्ठी एतस्याः, एतयोः, एतासां। सप्तमी एतस्यां, एतयोः, एतासु।
एतत् यह नपुंसकलिंग। प्रथमा एतत् एते एतानि। द्वितीया एतत् एते एतानि। तृतीया एतेन एताभ्याम् एतैः। चतुर्थी एतस्मै एताभ्याम् एतेभ्यः। पंचमी एतस्मात् एताभ्याम् एतेभ्यः। षष्ठी एतस्य एतयोः एतेषाम्। सप्तमी एतस्मिन् एतयोः एतेषु। अस्मद् मैं हम। प्रथमा अहम् आवाम् वयम्। द्वितीया माम् आवाम् अस्मान्। तृतीया मया आवाभ्याम् अस्माभिः। चतुर्थी मह्यम् अथवा मे आवाभ्याम् अस्मभ्यम्। पंचमी मत् आवाभ्याम् अस्मत्। षष्ठी मम आवयोः अस्माकम्। सप्तमी मयि आवयोः अस्मासु। युष्मद् तु तुम्। प्रथमा त्वम् युवाम् यूयम्। द्वितीया त्वाम् युवाम् युष्मान्। तृतीया त्वया युवाभ्याम् युष्माभिः। चतुर्थी तुभ्यम् युवाभ्याम् युष्मभ्यम्। पंचमी त्वत् युवाभ्याम् युष्मत्। षष्ठी तव युवयोः युष्माकम्। सप्तमी त्वयि युवयोः युष्मासु।